ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां श्रीतां कुरुवे तर्कसङ्ग्रहदीपिकां वन्दे गुरुं शिवं साम्बं दक्षिणामूर्तिमव्ययं यद्वन्दनेन मन्दोऽपि विन्देद् गुरुसमानताम्। तत्र आदौ किञ्चिदिव दीपिकां पठित्वा तदुत्तरं तस्य व्याख्यानं पठामः। एवं रीत्येव अग्रेपि भवतु इति। तत्र चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं शिष्टाचारानुमितश्रुतिबोधितकर्तव्यताकम् इष्टदेवतानमस्कारात्मकं मङ्गलं शिष्यशिक्षायै ग्रन्थतो निबध्नञ्चिकीर्षितं प्रतिजानीते निधायेति इति। इयं तर्कसङ्ग्रहदीपिका अन्नब्भट्टाचार्येणैव विरचिता। इयञ्च तर्कसङ्ग्रहस्य व्याख्या स्वयं रचितस्य तर्कसङ्ग्रहस्य स्वयमेव तैः व्याख्या रचिता। तत्र आदौ इदानीं मङ्गलवादः भवति। अत्र मङ्गलाचरणं किमर्थं कर्तव्यम् इति। मङ्गलाचरणं तु कृतमस्ति, तत् किमर्थं कर्तव्यम् इति स्वयं मङ्गलं कृत्वा पुनः तस्य आशयं। यतः स्वयं मङ्गलं किमर्थम् इत्युक्तौ तर्कसङ्ग्रहापेक्षया दीपिका तु पृथगेव ग्रन्थः भवति इत्यतः अस्यापि तर्हि पृथक् कृतेः नाम नूतनकृतेः अपि इदानीं परिसमाप्त्यर्थं निर्विघ्नपरिसमाप्त्यर्थम् एवमेव सम्प्रदायश्च अस्ति इत्यतः तदनुरोधेन अत्रापि विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशितां कुरुवे तर्कसङ्ग्रहदीपिकामिति आदौ तत्र मङ्गलाचरणं कृतम्। साम्बमूर्तिं विश्वेश्वरं नाम परमशिवं तत्र परमेश्वरं तावत् प्रणिपत्य एवमेव गिरां गुरुञ्च प्रणिपत्य गिरां गुरुमित्यत्र इति अत्र विद्यागुरोः विद्यागुरुरित्यभिप्रायः। अतः विद्यागुरुञ्च प्रणिपत्य तर्कसङ्ग्रहदीपिकां टीकां कुरुवे इति। तर्कसङ्ग्रहदीपिकाख्या इयं टीका। टीका इत्यनेनैव व्याख्या इति ज्ञायते। किमर्थम् इति चेत् शिशुहितां कुरुवे, शिशुहिता इयं टीका। शिशुर्नाम अत्रापि पुनः न तु स्तनन्धयः अपि तु अनधीतन्यायः इति एव अत्रापि स्वीकार्यम् इति किं सूक्ष्म नाम स्थूलरूपेण अस्य अभिप्रायः। इदानीं तदुत्तरं तर्कसङ्ग्रहस्थ श्लोकस्य मङ्गलाचरणस्य निधायेत्यादि श्लोकस्य इदानीम् अत्र व्याख्या क्रियते। अत्र किमिति चिकीर्षितस्य ग्रन्थस्य नाम कर्तुम् अभीप्सितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थम् इति मङ्गलस्य एकं विशेषणं। निर्विघ्नपरिसमाप्त्यर्थं किमर्थं मङ्गलं क्रियते? निर्विघ्नम् अस्य परिसमाप्तिर्भवतु इत्यतः तदर्थं क्रियते, तदेव प्रयोजनम्। एवमेव शिष्टाचार अनुमितश्रुतिबोधितकर्तव्यताकम्। शिष्टाचारेण अनुमिता या श्रुतिः, शिष्टाः नाम अत्र आगच्छति नाम ये प्रायः धर्मशास्त्रं जानन्ति अथ च धर्मशास्त्रमित्येव न अपि तु वेदादिकं जानन्ति, तद् विहितानि च नाम तत्तत् धर्मशास्त्रश्रुतिस्मृत्यादिषु विहितानि च कर्माणि आचरन्ति, तत्र विहितानि इति ज्ञात्वा ते भवन्ति शिष्टाः नाम प्रामाणिकाः इति स्वीकर्तुं शक्यते। तथा च प्रामाणिकाः तेषाम् आचारः नाम तेषाम् एवं रूपेण सम्प्रदायः अस्ति, तथा च ते आचरन्ति, तेन ज्ञायते, तेन अनुमिता श्रुतिः। तस्य आशयः कः इत्युक्तौ कदाचित् क्रियमाणस्य कर्मणः मूलं ज्ञायते नाम तद् अत्र विहितम्, अत्र एवं रूपेण कर्तव्यम् इति ज्ञायते। तत्र श्रुतिर्वा भवतु स्मृतिर्वा भवतु तत्तद्विधायकं श्रूयते च नाम तद् उपलभ्यते इति तदाधारेण अत्र क्रियते इति प्रायः ज्ञायते। किन्तु केचन आचाराः एवं भवन्ति, तेषां मूलं नाम तेषां प्रमाणं विधायकं वाक्यं श्रुतौ वा स्मृतौ वा उपलभ्यमानेषु
उपलभ्यमानेषु श्रुतिस्मृत्यादिषु नैवोपलभ्यते। उपलभ्यमानेषु इति किमर्थमित्युक्तौ श्रुतिरपि बहु विस्तृता इति ज्ञायते, किन्तु इदानीम् उपलभ्यमाना श्रुतिः बहु तस्य अतीव किम् अल्पीयः अंशः, अल्पीयानेव अंशः इदानीम् अस्माकम् उपलभ्यमानम् अस्ति, अंशः उपलभ्यते। अतः बहु नाम बहुविधाः श्रुतयः लुप्ताः इति ज्ञायन्ते। लुप्ताः नाम ते इदानीं पठनपाठनसम्प्रदाये न सन्ति, अतः तेषां विषये अस्माकं विज्ञानमेव नास्ति। तदर्थमेव च स्मृतीनां रचना कृता इति च ज्ञायते, किन्तु स्मृतिष्वपि कदाचित् नैवोपलभ्यते। किञ्चित् कर्म यद् अस्माभिरनुष्ठीयते तत् कर्म इत्यस्य आशयः आचारः इति तस्य उपलक्षणम् उच्यते। अतः तद् नैवोपलभ्यते, किन्तु प्रामाणिकैः तावत् तस्य अनुष्ठानं क्रियते इति दृश्यते। तेन किमुच्यते इत्युक्तौ प्रामाणिकैः नाम शिष्टैः अनुष्ठीयते इति इदमेव अत्र प्रमाणं। कुत्र तत्र तद्बोधिका श्रुतिरस्ति इत्यत्र प्रमाणम् इति स्वीकृत्य सम्प्रदायविदः इदानीं तत्र सरन्ति। एवं रूपेण एव अस्ति सम्प्रदायः। अत एव प्रकृते शिष्ट आचार अनुमित श्रुतिबोधिता कर्तव्यता। नाम शिष्टाचारः नाम शिष्टैः मङ्गलाचरणं क्रियते इति अस्ति। अतः शिष्टाचारेण अनुमिता श्रुतिः केयं श्रुतिः मङ्गलं कर्तव्यम् इति मङ्गलस्य कर्तव्यतां बोधयन्ती श्रुतिः अस्ति इति अनुमीयते। अतः सा भवति शिष्टाचारानुमिता श्रुतिः। श्रुत्या किं बोध्यते इत्युक्तौ कर्तव्यता बोध्यते। कर्तव्यता नाम कर्तव्यम् इति अस्य कर्तव्यता बोध्यते। का तादृशकर्तव्यता यस्य अस्ति तद्भवति कर्तव्यताकम्। तथा च शिष्टैः शिष्टानाम् आचारेण अनुमिताया श्रुतिः तादृशश्रुत्या च बोधिताया कर्तव्यता यस्य तत् शिष्टाचारानुमित श्रुतिबोधित कर्तव्यताकम् तत् किं मङ्गलं भवति। एवं तच्च पुनः इष्टदेवता नमस्कारात्मकम्। इष्टदेवता नाम प्रकृते यथा विश्वेश्वरं साम्बमूर्तिं तत्र निधाय हृदि विश्वेशम् इति वा भवतु। तथा च तादृशम् इष्टदेवता नमस्कारात्मकं मङ्गलं करोति सः। किमर्थं सः ग्रन्थादौ निबध्नाति नाम ग्रन्थस्य आदौ किमर्थं रचना तस्य उल्लेखः किमर्थं क्रियते। तत्र स्वयं तत्र मनसि मङ्गलाचरणं कृत्वा साक्षात् ग्रन्थस्य आरम्भः सम्भवति खलु इति चेत् उच्यते किमर्थम् अत्र निबध्नाति इत्युक्तौ शिष्यशिक्षायै ग्रन्थतः निबध्नन्श्चिकीर्षितं प्रतिजानीते। शिष्यशिक्षायै एवं रूपेण शिष्टाचारः अस्ति तत्र तस्य आचरणं मया क्रियते। भवद्भिरपि कर्तव्यं। भवद्भिर्नाम किं पठितृभिः। शिष्यशब्दः साक्षात् तेषां शिष्यपर एव न, अपि तु ये ग्रन्थं पठन्ति तत्परोपि इति स्वीकर्तुं शक्यते। तथा च शिष्यशिक्षायै अनन्तरकालीनैरपि एवं रीत्या अयं सम्प्रदायः अनुसरणीयः इति बोधयितुम् अत्र ग्रन्थादौ निबध्नन् चिकीर्षितं प्रतिजानीते। यदभिप्रेतं तत् तस्य प्रतिज्ञां करोति निधायेति इति अस्य विवरणं जातम्। इदानीम् आशंका ननु मङ्गलस्य समाप्तिसाधनत्वं नास्ति। इदानीं मङ्गलाचरणं किमर्थं कर्तव्यम् इति प्रास्ताविक वाक्यैः ज्ञातम्। इदानीं तस्योपरि आशंका। मङ्गलं तावत् किमर्थं कर्तव्यम् इत्युक्तं निर्विघ्नपरिसमाप्त्यर्थम् इति खलु भवता उक्तं। तत् नैव सम्भवति। नाम तस्य निर्विघ्नपरिसमाप्तिः कार्यं तस्य कारणं च मङ्गलम् इति भवताम् अभिप्रायः, किन्तु तदेव न। तथा च तादृशकार्यकारणभावे व्यभिचारः अस्ति इति। नाम कारणत्वं यदा उच्यते तदा नियतपूर्ववृत्तित्वं कार्यनियतपूर्ववृत्तित्वं पूर्ववृत्ति खलु कारणं भवति। तर्हि नियतत्वम् एवं पूर्ववृत्तित्वम् इति अंशद्वयमस्ति। एवम् अनन्यथा सिद्धत्वं च अस्ति। तर्हि नियतत्वं नाम किम् इत्युक्तौ व्यापकत्वं, कार्यव्यापकत्वम् इति कारणलक्षणे प्रविष्टमस्ति। तथा च अस्य यदा व्यापकत्वस्य भङ्गो भवति तर्हि कः आशयः कार्यकारणयोः मध्ये व्याप्तिरस्ति इत्यर्थः। तथा च कार्यकारणम् एतादृशव्याप्तेः व्यभिचारः द्विविधः भवितुमर्हति।
अन्वयव्यभिचारः व्यतिरेकव्यभिचारश्चेति। तथा च कारणाभावेऽपि कार्योत्पत्त्या अन्वयव्यभिचारः व्यतिरेकव्यभिचारः व्यतिरेकव्यभिचारः इत्युक्ते कारणाभावेऽपि कार्योत्पत्त्या व्यतिरेकव्यभिचारः किं कारणसत्त्वेऽपि कार्य अनुत्पत्त्या अन्वयव्यभिचारः इति एवं रूपेण व्यभिचारद्वयं भवति। अनेन व्याप्तेः भङ्गः भवति। किमपि नास्ति, यत्र यत्र कार्यं तत्र तत्र कारणमिति खलु व्यापकत्वं। कार्यकारणयोर्मध्ये इदानीं व्याप्यव्यापकभावः नाम कार्यस्य व्याप्यत्वं कारणस्य व्यापकत्वम् अभिप्रेतमित्यर्थः। तर्हि यत् कारणं नास्ति चेदपि यदि कार्यस्य उत्पत्तिर्भवति तदानीं व्यतिरेकव्यभिचारः, कारणाभावेऽपि कार्योत्पत्त्या व्यतिरेकव्यभिचारः इति उच्यते। एवमेव कारणसत्त्वेऽपि कार्यं यदि न भवति तदानीम् अन्वयव्यभिचारः इति उच्यते। इदानीं व्यभिचारद्वयमपि व्यभिचारद्वयस्यापि शङ्का क्रियते अत्र। ननु मङ्गलस्य समाप्तिसाधनत्वं नास्ति। एवं खलु किमुक्तं, निर्विघ्नपरिसमाप्त्यर्थं। निर्विघ्नपरिसमाप्तिरेव अर्थः प्रयोजनं नाम कार्यं कस्य अस्य मङ्गलस्य। तर्हि तत् कार्यं जातं ग्रन्थ निर्विघ्नपरिसमाप्तिः, कारणञ्च मङ्गलं जातम्। अत्यनयोः मङ्गलस्य समाप्तिसाधनत्वं कारणत्वं नास्ति। किमर्थं, मङ्गले कृतेपि कादम्बर्यादौ समाप्त्यदर्शनात्। कादम्बरी इति प्रसिद्धमस्ति काव्यं। तत्र मङ्गलाचरणं कृतं तथापि तत् काव्यं मध्ये एव स्थगितम्। अतः तत्र समाप्तिर्नैव दृश्यते। तर्हि कारणमस्ति, कार्यं नास्ति। एवमेव समाप्त्यदर्शनात् मङ्गलाभावेऽपि किरणावली इति प्रदत्ते नास्तिकग्रन्थः स्वीक्रियते, न तु व्याख्या। किरणावली इति व्याख्यायां नास्तिकग्रन्थे समाप्तिर्नास्ति। यतः सः नास्तिकः, अतः सः शिष्टाचारस्य पालनं न करोति, अतः सः मङ्गलाचरणं न कृतवान्, तस्य ग्रन्थकर्ता। एवञ्च तत्र मङ्गलं नास्ति तथापि ग्रन्थसमाप्तिर्दृश्यते। तर्हि कारणाभावेऽपि कार्योत्पत्तिरस्ति इति समाप्तिदर्शनाच्च अन्वयव्यतिरेकव्यभिचारात्। अन्वयव्यभिचारात् इति कादम्बरीस्थले, किरणावलीस्थले व्यतिरेकव्यभिचारः इति व्यभिचारद्वयस्य सत्त्वे नाम व्यभिचारज्ञानं तावत् व्याप्तिज्ञानं प्रति प्रतिबन्धकं भवति। यतः अव्यभिचरितत्वम् इति व्याप्तेः शब्दान्तरं भवति अव्यभिचरितत्वम् इति उच्यते। अतः इदानीं व्यभिचारः अस्ति चेत् तर्हि व्याप्तिर्नास्ति। तर्हि व्याप्तिर्नास्ति चेत् व्यापकत्वं न सम्भवति। व्यापकत्वं न सम्भवति चेत् नियतत्वांशः कार्यनियतत्वम् इति न सम्भवति इति तद्घटितं कारणत्वं, कार्यनियतत्वघटितं कारणत्वम् अपि अस्य न सम्भवति इत्यतः अतः मङ्गलाचरणं न कर्तव्यं। किमर्थं कर्तव्यमिति भवता प्रतिज्ञातं तन्न सिद्धं, तत्र व्यभिचारः मया प्रदर्शितः इत्यतः मङ्गलाचरणं न कर्तव्यम् इति सिद्धम् इति आशंका। इत्याशंकायाम् उच्यते कादम्बर्यादौ विघ्नबाहुल्यात् समाप्त्यभावः, किरणावल्यादौ ग्रन्थात् बहिरेव मङ्गलं कृतम्, अतो न व्यभिचारः। भवता किमुक्तं, तत्र कादम्बरीस्थले मङ्गलाचरणं कृतं तथापि ग्रन्थसमाप्तिर्नैव दृश्यते इत्यतः अन्वयव्यभिचारः इति खलु उच्यते। तथा नास्ति। अत्र यत्किञ्चित् कार्यं प्रति एकस्य नाम कारणसामग्री अपेक्षते, एकमेव तत्र कारणं भवितुं नार्हति। यथा घटं प्रति न केवलं दण्डः, न केवलं चक्रं, न केवलं कपालः इत्येवं रूपेण तत्र एकैकस्य स्वातन्त्र्येण नाम कः, केवलं कपालः अस्ति तर्हि घटस्य निर्माणं सम्भवति वा इत्युक्तौ न सम्भवति। अतः तत्र कारणसामग्री अपेक्षते, सामग्री इति उच्यते। तत्र सामग्री नाम कारणसमुदायः। तथा च यथा कारणसमुदाये तत्र यथा दण्डकपालादिकम् अपेक्षते घटं प्रति, तद्वदेव प्रतिबन्धक अभावोऽप्यपेक्षते। सर्वत्र कार्यं प्रति कार्यस्य उत्पत्तौ प्रतिबन्धक अभावः अपि कारणं भवति। यदि किञ्चित् प्रतिबन्धकमस्ति चेत् सर्वं कार्यमस्ति। कारणानि सर्वाण्यपि नाम कारणसमुदायः अस्ति, तथापि यदि किञ्चित् प्रतिबन्धकमस्ति चेत् तर्हि कार्यं नोत्पद्यते। अतः प्रतिबन्धक अभावोऽपि कारणसामग्र्यां प्रविशति इति सर्वत्र उच्यते।
अथा च ग्रन्थसमाप्तिं प्रति न केवलं मङ्गलमेकमेव तत्र कारणम्, अपि तु तत्र प्रतिबन्धकमपि किञ्चित् विद्यते, तस्य अभावोऽप्यपेक्षते। प्रतिबन्धकं किम् इत्युक्तौ विघ्नबाहुल्यं। विघ्नः, विघ्नः नाम दुरितविशेषः इति उच्यते। विघ्नः तर्हि विघ्नस्य, इदानीं मङ्गलाचरणं क्रियते चेत् विघ्नस्य नाशः भवति, तद्वारा च ग्रन्थसमाप्तिर्भवति। अतः निर्विघ्न परिसमाप्त्यर्थम् इत्युक्तं। नाम विघ्न अभाव सहित ग्रन्थ परिसमाप्तिः नाम विघ्ननाशद्वारा ग्रन्थसमाप्तिं प्रति मङ्गलं कारणं भवति इति उच्यते। तर्हि अत्र यावन्मङ्गलं कृतं तदपेक्षया, नाम तेन मङ्गलेन यस्य दुरितविशेषस्य अथवा विघ्नस्य नाशः भवेत्, तदपेक्षया अधिक विघ्नस्य सत्वात् अत्र मङ्गलाचरणं कृतं चेदपि विघ्न बाहुल्यं नाम तदपेक्षया अतिरिक्तमपि अस्ति। अनेन अनाश्यं नाम नाशयोग्यं न भवति यत् तादृशमपि अस्ति किञ्चित् दुरितम् इत्यतः तद्वशादेव तस्य प्रतिबन्धकस्य सत्वादेव ग्रन्थस्य परिसमाप्तिर्न भवति इति कादम्बरीस्थले तत्र कारणं। तथा च किं जातमत्र अन्वयव्यभिचारः इति वक्तुं न शक्यते। अन्वयव्यभिचारः तदानीमेव आपादयितुं शक्यते यदि सर्वापि कारणसामग्री विद्यते तथापि कार्यं नोत्पद्यते चेदेव तत्र अन्वयव्यभिचारः। अत्र कारणसामग्र्यां तत्र प्रतिबन्धक अभावोऽप्यस्ति, प्रकृते तु प्रतिबन्धकमेव अस्ति विघ्नरूपेण इत्यतः प्रतिबन्धके सति असति प्रतिबन्धके कारणसत्त्वे यदि कार्यस्य अनुत्पत्तिः तदानीम् अन्वयव्यभिचारः, किन्तु प्रकृते तु प्रतिबन्धकमस्ति इत्यतः प्रकृते कारणस्य सत्त्वेपि कार्य अनुत्पत्त्या अन्वयव्यभिचारः इति वक्तुं न शक्यते इति अन्वयव्यभिचारस्य वारणं कृतम्। द्वितीयमस्ति किरणावल्यादौ व्यतिरेकव्यभिचारः कारणाभावेऽपि कार्योत्पत्त्या इति। अत्र किमुच्यते इत्युक्तौ अस्मिन् जन्मनि अयं नास्तिकः स्यादित्यतः अनेन मङ्गलाचरणं न कृतं, किन्तु अनेन पूर्वजन्मन्येव मङ्गलाचरणं कृतमिति ग्रन्थसमाप्त्या ज्ञायते इति उच्यते। नाम अत्र व्यभिचारः एव न सम्भवति इति उच्यते। तर्हि इदानीं न कृतं खलु, न दृश्यते खलु इति चेत् अस्माकं पुनर्जन्मसिद्धान्तः अस्ति आस्तिकदर्शनमिति, अत्र प्रेत्यभावः इति उच्यते। तर्हि तथा च अस्मिन् जन्मनि यद्यपि सः मङ्गलाचरणं न कुर्यात्, तथापि यदि तत्र निर्विघ्नं तत्र ग्रन्थस्य परिसमाप्तिर्जाता चेत् अनेन अनुमीयते यत् अनेन एतत् योग्यं, किमर्थं विघ्ननाशयोग्यं नाशकं यन्मङ्गलं तत् पूर्वमेव कदाचित् तेन कृतं स्यात् इत्यतः अत्र ग्रन्थसमाप्तिः दृश्यते। तथा च अवश्यं तत्र कारणमस्ति इति अनुमीयते इत्येव उच्यते। अतः न व्यतिरेक कारणं नास्ति इति वक्तुं न शक्यते। जन्मान्तरे ग्रन्थाद् बहिरेव इत्यस्य कः आशयः इत्युक्तौ ग्रन्थाद् बहिर्नाम कदाचिदेवं स्यात् ग्रन्थे तस्य निबन्धनं नाम तस्य लेखनं तेन नैव कृतं स्यात् इति एकः पक्षः। द्वितीयः अत्र तु व्याख्यानानुरोधेन तु जन्मान्तरे तेन कृतमिति उच्यते। अतः जन्मान्तरे एव तेन मङ्गलं कृतम् इति उच्यते। ग्रन्थात् बहिरेव मङ्गलं कृतम् अतो न व्यभिचारः इति अत्र उच्यते। अस्य इदानीं व्याख्यां पठामः। एतावत् ग्रन्थस्य वन्दे गुरुं शिवं साम्बं दक्षिणामूर्तिमव्ययं यद्वन्दनेन मन्दोऽपि विन्देद् गुरुसमानताम् इति नीलकण्ठप्रकाशस्य मङ्गलाचरणम्। अत्र पुनः दीपिकायाः मङ्गलाचरणस्य प्रास्तावनम् उच्यते। प्रारीप्सितग्रन्थस्य निर्विघ्नपरिसमाप्तये समाचरितं मङ्गलम् ईश्वरनत्यात्मकं शिष्यशिक्षायै निबध्नञ्चिकीर्षितं प्रतिजानीते विश्वेश्वरमिति। तत्रापि पुनः तदेव प्रारीप्सितस्य ग्रन्थस्य नाम प्रारब्धुम् अभीप्सितस्य इष्टस्य ग्रन्थस्य निर्विघ्नपरिसमाप्तये समाचरितं मङ्गलम् ईश्वरनत्यात्मकं शिष्यशिक्षायै निबध्नञ्चिकीर्षितं प्रतिजानीते। अत्र किमपि बहु विवरणं नापेक्षते, पूर्वं दत्तमेव तादृशमेव अस्ति। इदानीं विश्वेश्वरं साम्बमूर्तिमित्यस्य किञ्चित् विवरणं दीयते। विश्वेश्वरमिति गिरां गुरुं निखिलविद्यानाम् उपदेष्टारम् इति उच्यते। इदमपि ईश्वरे विशेषणं। तत्रापि
गिरां गुरुमिति परमेश्वरस्यैव विशेषणमिति आचार्याणाम् अत्र अभिप्रायः। तथा च ईश्वरः एव सर्वस्यापि कारणं भवति, अतः तस्य अनुग्रहेण विना विद्याप्राप्तिरिति न सिद्ध्यति इत्यतः तदपि गिरां गुरुमित्यपि विश्वेश्वरस्यैव किं विशेषणमिति अत्र उच्यते। निखिल विद्यानाम् उपदेष्टारम् इदमपि ईश्वरे विशेषणं। गिरं गुरुमिति पाठान्तरमस्ति। तत्र तस्मिन् पाठे तु सरस्वतीं विद्यागुरुञ्च प्रणिपत्येत्यर्थो बोध्यः। तत्र तु विद्यागुरोः ग्रहणं कर्तुं शक्यते गिरं गुरुम् इति पाठे इति उच्यते। स्वग्रन्थस्य इतरग्रन्थेन अगतार्थतां दर्शयति। तर्हि बहवः ग्रन्थाः विद्यन्ते खलु, पुनः किमर्थं नाम यदा अन्नंभट्टाचार्यैः अयं ग्रन्थः रचितः तस्मिन् समये किम् अन्ये न्यायग्रन्थाः न सन्ति वा, अयम् अपूर्वः ग्रन्थः एभिः किं रच्यते वा इत्युक्तौ तथा नास्ति, सन्ति। तर्हि अस्य ग्रन्थस्य का आवश्यकता अस्ति इत्युक्तौ तर्हि अस्य अपूर्वता नाम इतरग्रन्थेन अगतार्थता नाम किं, तेन अन्ये नाम विद्यमानैः ग्रन्थैः इदानीं प्रारीप्सितग्रन्थेन यत् प्रयोजनं सिद्ध्यति तत् प्रयोजनं नैव सिद्ध्यति। तर्हि किं तादृशं प्रयोजनम् इत्युक्तौ शुचुहिताम् इति। ते सर्वेपि ग्रन्थाः बहु विस्तृताः विद्यन्ते, न्यायभाष्यादयः ग्रन्थाः। अतः ये न्यायशास्त्रम् इदानीं प्रवेष्टुं वाञ्छन्ति तेषां कृते ते योग्याः न भवन्ति इत्यतः अत्र तेषां नाम शिशु नाम येषां प्रविष्टारः ये भवन्ति तेषाम् उपयोगाय अयं ग्रन्थः रच्यते इति अस्य अगतार्थता अपूर्वता अस्ति इति उच्यते। अग्रन्थेन अगतार्थतां दर्शयति शिशुहितामिति। तर्कसङ्ग्रहदीपिकां तर्कसङ्ग्रहार्थप्रकाशिकां दीपिकां नाम प्रकाशिकाम् इति उच्यते। जातम् आचरितस्य मङ्गलस्य तन्निबन्धनस्य च फलं दर्शयति चिकीर्षितस्येत्यादिना। चिकीर्षितस्य ग्रन्थस्य इत्यादिकं जातं। शिष्यशिक्षायै शिष्येति शिक्षा नाम का? शिक्षा नाम अनुमितिरूपं ज्ञानम् अनुमानप्रकारस्तु ग्रन्थाः। इदानीं शिष्यशिक्षायै इति उक्तं खलु, इदानीम् एतादृशाः विषयाः अस्यां व्याख्यायाम् अपूर्वाः, अन्यत्र न विद्यन्ते इति उच्यते खलु। इदानीं शिक्षा नाम किं? प्रायः बोधनम् इति उच्यते। नाम तर्हि तेषां बोधः, शिष्याणां बोधो भवतु इति खलु अत्र गुरुः किम् उपदिशति। तर्हि शिक्षा कीदृशी भवेत् इत्युक्तौ ज्ञानरूपा सा। नाम तेषां बोधः नाम ज्ञानं। तत्रापि ज्ञाने कीदृशं ज्ञानं, प्रत्यक्षात्मकं वा अनुमित्यात्मकं वा इत्युक्तौ अनुमित्यात्मकं ज्ञानं तेषां भवतु इति अभिप्रायः। तर्हि शिक्षा नाम का इत्युक्तौ अनुमितिरूपं ज्ञानं। यदा अनुमितिरूपं ज्ञानम् इत्युच्यते तस्य प्रकारः वक्तव्यः, विशेष्य तस्य प्रकारः कथं भवेत्। इदानीम् अनेन यदि मङ्गलाचरणं कृतं चेत् अनेन शिष्याणां शिक्षा भवतु इति खलु मङ्गलाचरणं क्रियते। तर्हि शिक्षायाः अनुमितेराकारः कः इति चेदुच्यते अनुमानप्रकारस्तु ग्रन्थाः मङ्गलोत्तरकालावच्छिन्न आरम्भविषयाः कृतमङ्गल गुरुकर्तृकत्वात् तर्कसङ्ग्रहादिवत् इति। ग्रन्थाः सर्वेपि ग्रन्थाः मङ्गलोत्तरकालावच्छिन्न आरम्भविषयाः, मङ्गलाचरणोत्तरकाले एव आरब्धाः भवन्ति, अतः आरम्भविषयाः भवन्ति ग्रन्थाः। किमर्थं? कृतमङ्गल गुरुकर्तृकत्वात्। कृतं यन्मङ्गलं तस्य कर्ता कः? गुरुः। अतः कृतमङ्गल गुरुकर्तृकत्वम् इति ग्रन्थेषु विद्यते, यथा तर्कसङ्ग्रहे आचार्यैः कृतम्। अतः आचार्यैः मङ्गलाचरणं कृतं। तर्हि किमर्थं कृतम् इति चेत् मङ्गलाचरणोत्तरमेव ग्रन्थस्य आरम्भो भवेत्। तर्हि अनेन किं ज्ञायते? ग्रन्थाः सर्वेपि मङ्गलोत्तरकालावच्छिन्न आरम्भविषयाः भवन्ति। किमर्थम्? आचार्यैः मङ्गलाचरणं क्रियते, नाम कृतमङ्गलगुरुकर्तृकत्वम् इति ग्रन्थेषु विद्यते। नाम आचार्यैः आचार्यकर्तृक ग्रन्थेषु सर्वत्रापि मङ्गलाचरणस्य उत्तरमेव ग्रन्थस्य आरम्भः अस्ति इत्यतः अस्माभिरपि यदा कदाचित् ग्रन्थस्य आरम्भः क्रियते तदा अस्माभिरपि मङ्गलाचरणं कृत्वा एव ग्रन्थस्य आरम्भः कर्तव्यः इति अस्माभिरपि इति एवं रूपेण तस्य ज्ञानं। तर्हि तस्य
ज्ञानस्य आकारः एवं रूपेण भवति। अयं अनुमानप्रयोगस्तु इत्यस्ति खलु, अयं विषयः अत्र अपूर्वः अस्ति। ग्रन्थाः मङ्गलोत्तरकालावच्छिन्न आरम्भविषयाः कृतमङ्गलगुरुकर्तृकत्वादिति। प्रतिजानीते निधायेति, शिष्यावधानायेति शेषः, नाम शिष्यावधानाय प्रतिजानीते, चिकीर्षितं प्रतिजानीते, किमर्थं शिष्य अवधानाय प्रतिजानीते, नाम ते ते सम्यक् गृह्णन्तु इति कृत्वा प्रतिजानीते निधायेति जातम्। अवधानञ्च किं रूपम्, शिष्य अवधानाय इत्युक्तं खलु, अवधानं किं रूपम् इत्युक्ते जागरूकता, जागरूकता अवधानं नाम। तर्हि जागरूकता इत्यस्यापि पुनः विवरणं दीयते, विषयान्तरसञ्चाररहित मनस्कत्वम् इति यावत्, इति यावत् इति यदा भवति तस्य अर्थः कः इत्युक्तौ विषयान्तरसञ्चाररहित मनस्कत्वम् इति अनेन यावत्, नाम इत्यनेन भागेन यः अर्थः बोध्यते सः अर्थः अस्य भवति, कस्य, जागरूकता इत्यस्य भवति इति अर्थः। यावत् इति यत्र क्वापि वा भवति ततः प्राग् इति यावत् इति भवति खलु, इति इत्यतः प्राक् यः भागः विद्यते तावता भागेन, तावता अथवा शब्देन वा भवतु वाक्येन वा भवतु, ततः प्राक् उक्तस्य पदस्य अर्थः ज्ञायते अथवा तस्य विवरणम् एतावद् भागेन भवति इति अभिप्रायः सर्वत्र। तथा च विषयान्तरसञ्चाररहित मनस्कत्वं नाम तेषाम् अवधानम् इदमेव। अवधानं नाम मनः विषयान्तरे मा सञ्चरतु, नाम तत् मैण्ड् प्रेजेन्स् इति वक्तुं शक्यते। साधारणतया कक्ष्यासु सर्वत्रापि छात्राणां बाडी प्रेजेंट मैण्ड् एब्सेंट इति उच्यते। गिरिधरन् वदन्तु। क्षम्यताम्, अत्र मदीयपुस्तके भवद्भिः उक्तम् अनुमानं नास्ति। कः ग्रन्थः आश्रयितव्यः इति सूचयन्तु। पूर्वमेव उक्तप्रकारेण अत्र तत्र कदाचित् मया स्वीकृतः ग्रन्थः आन्ध्रलिप्याम् अस्ति, अतः किञ्चित् दाक्षिणात्यपाठः भवति। अयं यदा एतादृशस्थलेषु क्वचित् लोपः नाम अस्ति चेत् तत् कृपया तत्रैव विलिख्य पूरयन्तु इत्येव अहं सूचयिष्यामि। अतः एतत् समानः ग्रन्थः मया अन्यत्र नैव लब्धः अस्ति। अस्तु। इति अवधानं नाम इदं। ननु समाप्तिं प्रति मङ्गलस्य कारणता स्यात् चेत् तदा तदाचरणं युज्यते। यदि मङ्गलाचरणं मङ्गलस्य समाप्तिं प्रति कारणत्वं स्यात् तदा खलु तस्य आचरणं कर्तव्यं। सैव न सम्भवति कारणतैव न सम्भवति इति आशङ्कते नन्विति। तदेव ननु कादम्बर्यादौ समाप्त्यदर्श मङ्गले कृतेपि कादम्बर्यादौ समाप्त्यदर्शनात् किरणावल्यादौ समाप्त्यदर्शनाच्च अन्वय मङ्गलाभावेपि किरणावल्यादौ समाप्त्यदर्शनाच्च अन्वयव्यतिरेकाभ्यां व्यभिचारादिति चेत् इति पर्यन्तम्। अन्वयव्यतिरेक व्यभिचार ज्ञानरूप प्रतिबंधक सत्वात् नियतान्वयव्यतिरेक सहचार निश्चय रूप कारणता कारण असंभवेन न कारणत्व निश्चयः इत्यभिसन्धिः। तदेव मया पूर्वम् उक्तं खलु, अन्वयव्यतिरेक व्यभिचार ज्ञानेन कस्य प्रतिबन्धो भवति इत्युक्तौ नियत अन्वयव्यतिरेक सहचार निश्चय रूप कारण। कारण नाम किमुक्तं, कारणता नाम नियतत्वे सति पूर्ववर्तित्वं, कार्यनियतत्वे सति पूर्ववर्तित्वं। तर्हि एता अत्र नियतत्वांशः अन्वयव्यतिरेक सहचाररूपः भवति। तर्हि तादृश नियतत्वं प्रति प्रतिबन्धकं भवति अन्वयव्यतिरेक व्यभिचारज्ञानं। तथा च अन्वयव्यतिरेक व्यभिचारज्ञानरूप प्रतिबन्धकसत्वात् किं प्रति प्रतिबन्धकत्वं, कारणत्वग्रहं प्रति प्रतिबन्धकत्वम्। अतः नियतान्वयव्यतिरेक सहचार निश्चय रूप, निश्चयः नाम किं, का ज्ञानं खलु। तर्हि नियत अन्वयव्यतिरेक निश्चयः एव कारणता, निश्चयः यदा भवति तदैव कारणता सिद्ध्यति। तर्हि एतादृश निश्चयं प्रति नियतान्वयव्यतिरेक सहचार निश्चयं प्रति अन्वयव्यतिरेक व्यभिचारज्ञानं प्रतिबन्धकम्। अतः व्यभिचारज्ञानम् इदानीं दर्शितमस्ति, अतः तत्र प्रतिबन्धकस्य सत्वात् एतादृश निश्चयस्य असिद्ध्या निश्चयः न संभवति, प्रतिबध्यते इत्यतः तत्र कारणताग्रहः न संभवति। कारण असंभवेन न कारणत्व निश्चयः इति अभिसन्धिः। अतः इति चेत् उच्यते किमिति,
कादम्बर्यादौ विघ्नबाहुल्यात् समाप्त्यभावः अतः न व्यभिचारेण न व्यभिचारः इत्यनेनान्वयः अग्रे यत् न व्यभिचारः इति अस्ति तेन सह अस्य अन्वयः कर्तव्यः। विघ्न अन्यून संख्याकस्य बलवत्तरस्य वा मंगलस्य विघ्न निरसनद्वारा समाप्ति साधनत्वेन तादृशमङ्गलाभावात् नान्वयव्यभिचारः इति भावः। तर्हि विघ्नस्य नाम यावान् विघ्नः तावन् मङ्गलम् अथवा विघ्नापेक्षया अधिकं वा मङ्गलम् इति अपेक्षते। तदानीमेव तादृशमेव मङ्गलं विघ्नस्य नाशद्वारा ग्रन्थसमाप्तिं प्रति कारणं भवति। विघ्न अन्यून संख्याकस्य मङ्गलस्य बलवत्तरस्य नाम विघ्नापेक्षया अधिकं वा स्यात् मङ्गलं। तर्हि इदानीं प्रश्नः कदाचित् भवेत्, तर्हि विघ्नः कियान् अस्ति इति अस्माभिः कथं भवति, अस्माभिः कथं ज्ञायते इति चेत् न ज्ञायते। अत एव सर्वत्र पापशङ्कया एव सर्वत्र धर्माचरणं। बहुत्र स्थलेषु मया कृतं स्यात् पापं किञ्चिदिति सर्वदा यदा गङ्गादिषु स्नानं क्रियते तदा बहु बृहत् सङ्कल्पः एकः भवति, किं ज्ञाताज्ञात दोष निबर्हणार्थम् इत्यादिकं बहु तत्र महासङ्कल्पः एव क्रियते। तत्सर्वं अस्माभिः कृतमिति इत्यत्र निश्चयः नास्ति, किन्तु कदाचित् कृतं स्यात् खलु इति स्वरूपयोग्यता तु सम्भवति सर्वस्यापि इत्यतः सर्वत्र पापशङ्का तु भवत्येव। अतः मया कृतं मम बहु मंगल किं विघ्न दुरितम् आचरितं स्यात्, कदाचित् जन्मान्तरेष्वपि कदाचित् कृतं स्यात्, अतः तदनुरोधेनैव मङ्गलाचरणं क्रियते। तर्हि इदं मङ्गलं युक्तं वा न वा नाम तत् यथायोग्यं कृतं वा न वा इति कथं ज्ञायते। यदि ग्रन्थसमाप्तिर्भवति चेत् सम्यक् कृतमित्याशयः, यदि न भवति चेत् तदा बहवः विघ्नाः यदा दृश्यन्ते तर्हि पुनः पुनः तेन प्रायः मङ्गलं वा कृतं कर्तव्यं भवेत्। अन्यथा तेन एवं निश्चीयते यत् मया बहु दुरितं कृतं, मया इदं नैव कर्तुं शक्यते इत्यतः तेन मध्ये एव तत् त्यक्तं वा स्यात् इत्येवं रूपेणैव तद्भवति। अत्र अस्माभिः इयत्ता मङ्गलस्य इयत्ता एतावन् मङ्गलं क्रियते चेत् अवश्यं ग्रन्थस्य परिसमाप्तिर्भवति इति तत्र नियमः किमपि न वक्तुं शक्यते। विघ्न अन्यून संख्याकस्य बलवत्तरस्य वा मङ्गलस्य विघ्न निरसनद्वारा नाम विघ्न नाशद्वारा समाप्ति साधनत्वेन समाप्ति साधनत्वम् अस्ति। तादृश मङ्गलस्य अभावात् कुत्र कादम्बर्यादौ तादृशं नाम विघ्न अन्यून संख्याकस्य बलवत्तरस्य वा मङ्गलस्य अभावेन नान्वयव्यभिचारः नाम एतादृशस्यैव मङ्गलस्य निर्विघ्न परिसमाप्तिं प्रति कारणत्वं विघ्न निरसनद्वारा ग्रन्थसमाप्तिं प्रति कारणत्वम् इत्यस्ति। अतः कारणता यादृश कारणता अंगीकृता तादृशी कारणता तत्र नास्ति मङ्गले इत्यत एव तत्र कारणसत्त्वेपि कार्यानुत्पत्त्या व्यतिरेकव्यभिचारः अन्वयव्यभिचारः इति वक्तुं नैव शक्यते इति उच्यते। नान्वयव्यभिचारः इति भावः। किरणावल्यादौ ग्रन्थाद् बहिरेव मङ्गलं कृतं। ग्रन्थाद् बहिः कुत्र बहिरेवेति जन्मान्तरे एवेत्यर्थः। अतः कुतश्चित् ग्रन्थकर्तुः नास्तिकत्वेपि नक्ष्यति। अतः अस्मिन् जन्मनि सः नास्तिकः स्यात्, किन्तु तेन पूर्वजन्मनि सः आस्तिकः एव स्यात्। तदानीं बहु किमपि मङ्गलं नाम मङ्गलाचरणं नाम किमपि नाम देवतास्तवपाठादिकं वा अथवा बहु वा किमपि स्तोत्रपाठादिकं तेन रचितं स्यात्। अतः तदेव प्रकृतिग्रन्थस्य मङ्गलरूपं स्यात्। अतः प्रकृते अस्मिन् नाम अस्य ग्रन्थस्य परिसमाप्तौ किमपि विघ्नाः न सन्ति इत्यतः ग्रन्थः परिसमाप्तः विघ्नविरहेण इति ज्ञायते इति उच्यते। अतः इति तादृशमङ्गलस्य विघ्नध्वंसद्वारा सत्त्वात् न व्यतिरेकव्यभिचारः इत्यर्थः। एवञ्च कारणत्वं सिद्ध्यति इति भावः। एवञ्च कारणत्वं नाम मङ्गलस्य समाप्ति कारणत्वं सिद्ध्यति नाम अनेन निश्चितमेव इति। परेतु अतः उक्तहेतुद्वयात् नाम न अन्वयव्यभिचारः व्यतिरेकव्यभिचारः इत्याहुः। नाम अत्र परेतु इति अन्येषां दीपिकायाः व्याख्यानं कथं भवति इत्युक्तौ उक्तहेतुद्वयात् नाम एकत्र तु प्रतिबन्धकसत्त्वात् न अन्वयव्यभिचारः, अपरत्र तु कारणस्य सत्त्वात् नव्यतिरेकव्यभिचारः इति उक्तहेतुद्वयात् नव्यभिचारो नान्वयव्यतिरेकव्यभिचारः इत्याहुः इति अन्येषां
व्याख्यानं भवति। यदि एभिस्तु कथं कृतं किम् विघ्नान्यूनसङ्ख्याकस्य बलवत्तरस्य वा मङ्गलस्य कारणत्वम् इति अत्र उक्तं। मूलस्य यथाश्रुतस्यैव किं विवरणं सम्भवति इति परेतु इत्यादिना ज्ञायते। मणिकृतः नाम तत्त्वचिन्तामणिः इति गङ्गेशोपाध्यायाः इति सन्ति। तेषां ग्रन्थः भवति तत्त्वचिन्तामणिः इति। नव्यन्यायस्य आरम्भः ततः प्रभृत्येव जातमित्युच्यते। अतः मणिकृतः नाम गङ्गेशोपाध्यायः। मणिकृतस्तु मङ्गलस्य विघ्नध्वंस एव फलं समाप्तिस्तु स्वसामग्री वशादेवेत्या इत्याहुः इति। नाम इदानीं ग्रन्थसमाप्तिं प्रति मङ्गलं न कारणम्, अपितु विघ्ननाशं प्रत्येव कारणं भवति। तथा च मङ्गलस्य विघ्ननाशः एव कार्यं, न तु ग्रन्थसमाप्तिः। तर्हि ग्रन्थसमाप्तिस्तु स्वबुद्धिप्रतिपादिसामग्रीवशादेव भवति। नाम ग्रन्थोपकृत्तुः प्रतिभादिवशादेव भवति। तर्हि तस्य आशयः कः? तर्हि किरणावल्यादौ कादम्बर्यादौ तेन मङ्गलाचरणं कृतं, विघ्नः नष्टः, किन्तु ग्रन्थकर्तुः तावत् सामर्थ्यं नास्ति यत् ग्रन्थस्य परिसमाप्तिर्भवेदिति। नाम स्वसामर्थ्यापेक्षया ग्रन्थः नाम चिकीर्षितः ग्रन्थः अधिकः, अतः तस्य सामर्थ्यं तत्र नालम् इत्यतः अतः तत्र ग्रन्थसमाप्तिर्न जाता इति तत्र समाधानम् उच्यते। अन्यत्र तु मङ्गलं तु तेन कृतमेव, विघ्नः नास्ति इति यदि अस्ति चेत् तर्हि मङ्गलमस्ति, जन्मान्तरम् अपि जन्मान्तरे एव तेन मङ्गलं कृतं स्यात्। तथा च ग्रन्थसमाप्तिस्तु स्वसामग्रीवशात् स्वबुद्धिप्रतिभादिसामग्रीवशादेव इति अयं विषयः मुक्तावल्यादौ अपि विद्यते। व्याख्यायाः अपूर्वता अत्रापि ज्ञायते। बहवः विषयाः मुक्तावली दिनकर्यादौ विद्यमानाः अपि अत्र विद्यन्ते। इति नव्यनैयायिकानां मतमिदं। मणिकृतस्तु इति अनेन अत्र नव्यनैयायिकानां मतमुक्तं। तथा च ग्रन्थसमाप्तिं प्रति मङ्गलं न कर्तव्यं, विघ्ननाशं प्रत्येव मङ्गलं कर्तव्यम् इति एतेषाम् आशयः। मणिकृतस्तु मङ्गलस्य विघ्नध्वंस एव फलं समाप्तिस्तु स्वसामग्रीवशादेवेत्याहुः एतत् तत्त्वम् अस्मदीयचिन्तामणिव्याख्यायाम् अनुसन्धेयम्। च नाम अत्र नीलकण्ठप्रकाशिकाकारैः चिन्तामणेः नाम तत्त्वचिन्तामणेरपि व्याख्या कृता इति अनेनैव ज्ञायते। सा का इति तु नैव ज्ञायते, तत्र ज्ञातव्यम् इति उच्यते। तर्हि अत्रैव समापयामः।